येनाक्षरसमां नायमति वाक्यकारः वैयाकरण सिद्धांत कौमुदी कारक प्रकरणे येनांग विकारः इति सूत्रम् अस्माकं चर्चा विषयः। ह्यः मया किञ्चित् आरब्धं तत् सूत्रं तद्वयम् अग्रे इदानीं नयामः। अङ्गानि अस्य सन्ति इति अङ्गं शरीरम् इत्यर्थः। अङ्गशब्दात् वस्तुतः अच् प्रत्ययः अर्श आदिभ्यो अच् इति अच् प्रत्ययान्तः शब्दः एषः। मतुपर्थे अच् प्रत्ययः भवति, मत्वर्थीयः अच्, तस्मात् अङ्गशब्दः निष्पद्यते। अङ्गस्य विकारः अङ्गविकारः, तत्र षष्ठी तत्पुरुषः। तर्हि अत्र द्विपदं सूत्रं येन अङ्गविकारः इति तत्र सूत्रं भवति। तत्र पश्यतु, तृतीया एकवचनं येन इति, अङ्गविकारः इति प्रथमा एकवचनं, तृतीया इति अनुवर्तते। तत्र कर्तृकरणयोस्तृतीया इति सूत्रात् तृतीया इति पदम् अनुवर्तते। एवं सूत्रस्य अर्थः भवति, तत्र एतदुक्तम् अङ्गशब्दः अत्र अङ्गसमुदाये शरीरे वर्तते। येन इति च तदवयवः हेतुत्वेन निर्दिश्यते। अत्र अर्थः एवं भवति, येन अङ्गेन विकृतेन अङ्गिनः विकारः लक्ष्यते। तदेव अहं तत्र ह्यः उक्तवान्। यदा एकव्यक्ति सः कदाचित् तस्य एकस्य अङ्गस्य दोषः अस्ति इति कृत्वा कोऽपि विकारः अस्ति, तेन तस्यैव व्यवहारः भवति तदुपयुज्य। यदा उदाहरणं, यः द्रष्टुं न शक्नोति तर्हि सः अन्धः इत्युच्यते। तर्हि अन्धः इति व्यक्तिविशेषस्य विकारः इव भवति। वस्तुतः तस्य नेत्रयोः सामर्थ्यं नास्ति इत्येव अस्ति, व्यक्तेः अन्यसामर्थ्यं सर्वमस्ति, परन्तु यत्र विकारः अस्ति अङ्गविकारः, तेन विकारेण व्यक्तिः विशिष्यते, तस्य व्यवहारः भवति, तस्य लक्षणं भवति। तस्मिन् सन्दर्भे येन अङ्गेन अङ्गिनः विकारः लक्ष्यते। अङ्गी इत्युक्ते अङ्गं यस्य अस्ति सः अङ्गी, अर्थात् तस्य स व्यक्तिविशेषः। अङ्गं नाम शरीरावयवः, अङ्गसमुदायः, शरीरम्। अङ्गी इत्युक्ते यस्य शरीरमस्ति सः अङ्गी। तर्हि अङ्गेन, अङ्गी इत्यस्य तत्र किं भवति, येन अङ्गेन विकृतेन अङ्गिनः विकारः लक्ष्यते। कस्यचित् एकस्य अवयवस्य दोषः अस्ति, तेन द्वारा तद्व्यक्तिविशेषस्य यदि यदि तस्य तं लक्ष्यते, यदि सः विकारः लक्ष्यते, अङ्गिनः विकारः लक्ष्यते, तर्हि तत्र तद् अङ्गं येन अङ्गेन विकृतेन इति तस्य अङ्गस्य अङ्गात्, तत् अङ्गवाचकशब्दात् तत्र तृतीया भवति इति तस्य आशयः। तत्र एवमस्ति, यदा अक्ष्णाकाणः इति उदाहरणं तत्र अस्ति। अक्ष्णाकाणः, काणः इति तत्र किमस्ति, एकनेत्रं तस्य द्रष्टुं न शक्नोति, एकाक्षी, एकं द्रष्टुं न शक्नोति, एकं चलति, तर्हि तादृशः भवति काणः इति उच्यते। तर्हि काणः इति
तत्र व्यक्ति अस्ति, तस्य विशेषणम् अभवत् काणः इति। तत्र काणत्वं केन अवयवेन? अक्षिणा। तर्हि तत्र येन तत्र अक्षिणः विकारेण विकृतम् अङ्गम् अक्षि, तेन अङ्गेन अङ्गिनः विकारः लक्ष्यते काणः इति। काणः इति व्यक्तिविशेषस्य विशेषणम्। परन्तु तस्य कारणं किमस्ति? तस्य कारणं नाम एकस्य अङ्गस्य दोषः, विकारः। तर्हि एवं तत्र भवति। तर्हि येन विकृतेन अङ्गेन अङ्गिनः विकारः लक्ष्यते, तस्मात् द्वितृतीया विभक्ति भवति इति अस्ति। तदेव पादेन खञ्जः, कश्चन खञ्जः इति पङ्खुः इति अस्ति। कश्चन पङ्खुः इति पादं न लक्ष्यते। पङ्खुः इत्युच्यते चेत् व्यक्ति लक्ष्यते। अथवा सः खञ्जः इत्यादिकं वयं वदामः, तस्य अवयवः उद्देशः नास्ति। तद् व्यक्ति तत्र लक्ष्यते, अङ्गी लक्ष्यते, न तु अङ्गं लक्ष्यते। परन्तु अङ्गी लक्ष्यते केन? येन विकृतेन अङ्गेन अङ्गी लक्ष्यते। तस्मात् येन अङ्गेन विकृतेन अङ्गी लक्ष्यते, तस्मात् अङ्गवाचकशब्दात् किं भवति? तृतीया विभक्ति भवति इति तस्य आशयः। तदेव तत्र दत्तमस्ति। भवन्तः तत्र पश्यन्तु। यदा येन अङ्गेन विकृतेन तत्र अङ्गिनः विकारः लक्ष्यते, ततः तृतीया स्यात्। अङ्गिनः विकृतिः विकृतेन अङ्गेन यदा लक्षिता भवति, पश्यतु, अङ्गिनः विकृति, काणत्वम्, अन्धत्वं, खञ्जत्वम् इत्यादि इत्यादि यत्किमपि अस्ति तत्सर्वं तत्र पृष्ठेण कुब्जः, कर्णाभ्यां बधिरः, एतत् सर्वम् एतादृश उदाहरणं। शिरसा खल्वाटः, एवं पादेन खञ्जः, एतत् सर्वं कथमस्ति? अङ्गिनः विकृतिः विकृतेन अङ्गेन लक्षिता भवति। यदा केशाः न सन्ति इति कृत्वा खल्वाटः, परन्तु तत्र खल्वाटः इति वदति चेत् तस्य केशाः न सन्ति इति न, व्यक्तेः विशेषणं भवति, व्यक्तिमुद्दिश्य वदति, अङ्गिनः विकृतिः भवति तत्। तर्हि येन अङ्गेन यदा लक्षिता भवति, तदा विकृतात् अङ्गात् किं भवति? तृतीया विभक्ति भवति इत्यर्थः तस्य। एवं तत्र उदाहरणं पश्यतु। अक्ष्णाकाणः, देवदत्तः अक्ष्णाकाणः इति तत्र एकं वाक्यं पूर्वं तत्र कर्तृवाचकशब्दः तत्र स्वीकरणीयः। तत्र कः काणः? देवदत्तः अक्ष्णाकाणः इति। तत्र कथमस्ति तस्य समन्वयः? अत्र विकृतम् अङ्गम् अक्षि, देवदत्तस्य अक्षि विकृतमस्ति। तादृशेन अक्ष्णा किं भवति? अङ्गिनः देवदत्तस्य काणत्वम् इत्युक्ते आन्ध्यम्, अन्धता तत्र किं भवति? लक्ष्यते। अतः विकृताङ्गात् अक्ष्णः तृतीया विभक्ति भवति प्रकृतसूत्रेण इत्यर्थः। एवम् अन्येपि तत्र प्रयोगाः भवन्ति। यदा पादेन खञ्जः इति विकृतम् अङ्गं किमस्ति? पादः। अत्र विकृतम् अङ्गं पादः। तादृशेन पादेन कस्य? अङ्गिनः यज्ञदत्तस्य खञ्जत्वम् अथवा कुण्ठितपादशक्ति इति, अर्थात् तस्य पादशक्तिः कुण्ठिता अस्ति, इदानीं सम्यक् नास्ति। यज्ञदत्तस्य खञ्जत्वं लक्ष्यते। अतः विकृताङ्गात् पादात् तृतीया भवति इति प्रकृतसूत्रेण तत्र येनाङ्गविकारः इति सूत्रेण तत्र एवं भवति इत्याशयः। पश्यतु, तत्र एवमेव अन्य उदाहरणानि अपि स्वीकरणीयानि। यदा अहं पूर्वम् उक्तवान् शिरसा खल्वाटः, तत्र कथं भवति? शिरसा खल्वाटः इति विकृतम् अङ्गं शिरः, तादृशेन शिरसा
अङ्गिनः कस्यापि खल्वाटत्वं दृश्यते लक्ष्यते अतः विकृताङ्गात् शिरसः तृतीया भवति प्रकृतसूत्रेण इति सर्वत्र एवं समन्वयः करणीयः यदा पाणिना कुणिः कुणिः इत्युक्ते यदा कस्यापि हस्तस्य दुर्बलता अस्ति तर्हि पाणिना कुणिः इति उच्यते अनन्तरं पादेन खञ्चः उक्तं तत्र शिरसा खल्वाटः पृष्ठेन कुब्जः यदा पृष्ठभागे किञ्चित् एवमस्ति वक्रता अस्ति कर्णाभ्यां बधिरः तत्रापि एवमेवमस्ति कर्णः तत्र अङ्गम् अनन्तरं तस्य तेन तस्य एवं तस्य परिचयः भवति विशेषणं भवति तत्र एवमेव शरीरेण अतिस्थूलः तदपि भवति शरीरेण अतिस्थूलः इत्यत्र कथं भवति तत्र अतिस्थूलः इति अर्थात् तादृशेन शरीरेण अङ्गिनः देवदत्तस्य अतिस्थूलत्वं लक्ष्यते अतः विकृताङ्गात् तत्र शरीरात् तत्र किं भवति तृतीया भवति तत्र एवम् अस्माभिः तस्य समन्वयः करणीयः इति तर्हि येन विकृतेन अङ्गेन अङ्गिनः विकारः लक्ष्यते ततः तृतीया स्यात् इति सूत्रार्थः तत्र एतावदेव तस्य विवरणमस्ति तत्र पश्यामः वयं यदि तत्र एवमस्ति पश्यतु अत्र एक पदप्रयोजनमपि अस्ति अङ्गविकारः इति किमर्थम् इति तत्र एवमस्ति एतत् अन्यत् सर्वम् अस्माभिः इदानीं चर्चितं तत्र येन अङ्गेन एतत् सर्वं चर्चितम् अस्माभिः अक्ष्णाकाणः अक्षिसम्बन्धी काणत्वविशिष्टः देवदत्तः इति तस्य वाक्यं यदा अक्ष्णाकाणः देवदत्तः इति तस्य शाब्दबोधः एवं भवति अक्षिसम्बन्धी काणत्वविशिष्टः देवदत्तः इति तस्य शाब्दबोधः तथा भवति अस्तु नाम अङ्गविकारः किम् इति अस्ति अत्र पश्यतु अत्र अङ्गविकारः इति किमर्थम् अङ्गविकारेण अङ्गिनः विकारः यदि अङ्गविकारेण अङ्गिनः विकारः लक्ष्यते चेदेव तृतीया भवति यदि केवलम् अस्माकम् उद्देशः केवलम् अङ्गमेव अस्ति तर्हि तत्र तृतीया न भवति अक्षि काणम् अस्य तत्र पश्यतु अस्य अक्षि काणम् अस्य अक्षि तस्य काणमस्ति इत्युक्ते तस्य नेत्रे दृष्टि दर्शनशक्ति सामर्थ्यं वा नास्ति इत्यर्थः तत्र लक्ष्यं तस्य अक्षि अस्ति व्यक्ति नास्ति यदा खञ्चः काणः इत्यादि स्थानेषु लक्ष्यं व्यक्तिविशेषः अस्ति परन्तु अक्षिकाणमस्ति इत्यत्र अङ्गविकारेण अङ्गिनः विकारः न लक्ष्यते तत्र केवलम् अङ्गस्य विकारः इति लिमिटेड् अस्ति मर्यादितमस्ति केवलं तस्य एतस्य अङ्गस्य अक्षिकाणमस्य इति अस्ति यदा किञ्चित् सोफिस्टिकेटेड् अस्ति तत्र अर्थात् तत्र काणः इति विशेषणं नास्ति केवलम् एतदस्ति एतस्य नेत्रशक्तिः नास्ति इत्यर्थः तत्र लक्ष्यं केवलम् अवयवमेव अस्ति तत्र व्यक्ति तत्र नास्ति इत्यर्थः तद् द्योतयितुमेव सूत्रे अङ्गविकारः इति शब्दः तत्र दत्तः अन्यथा सः अर्थः न भवति पश्यतु अत्र वयं पश्यामः अत्र पश्यतु एनाङ्गेन इत्यादिना अक्ष्णाकाणः काणशब्दः काणत्ववति वर्तते काणवत्ववति पुरुषे वर्तते सम्बन्धः तृतीयार्थ काणत्वे एतत् सर्वम् उक्तं मया सम्बन्धस्य अस्तु यद्यपि एकमक्षि विकलं काणमित्युच्यते तदपि उक्तं कारणं काणः अन्धः एतयोः द्वयोः मध्ये भेदः अस्ति तत्र तथापि अवयवधर्मस्य शरीरे तदवच्छिन्नात्मनि व्यवहारो निरूढः तर्हि तस्मात् काणः इति उच्यते एतावदेव तत्रापि विवरणमस्ति बालमनोरमायामपि यत् मया प्रतिपादितं तदेव सर्वम् अत्र दृश्यते यद्यपि एकमक्षि विकलं काणमित्युच्यते तदेकवारं तद् द्रष्टव्यमस्ति पश्यतु कारणं तत्र केवलम् अवयवमेव लक्ष्यते काणम् अक्षि इत्येव लक्ष्यते तत्र अङ्गिनः न लक्ष्यते अङ्गिनः विकारः न लक्ष्यते इत्यर्थः
तावदेव तस्य विवरणमस्ति। तर्हि एतादृश अन्य उदाहरणानि द्रष्टव्यानि। अहं बहूनि उदाहरणानि अत्र दत्तवान्। इदानीं वयम् अग्रे गच्छामः। इत्थम्भूतलक्षणे इति सूत्रम्। इत्थम्भूतलक्षणे इति अग्रिमं सूत्रम्। इत्थम्भूतलक्षणे इत्यत्र एतत् सर्वं यदा वयं संस्कृतेन व्यवहरामः तर्हि एतत् सर्वम् अस्माकं नित्यभाषणेषु भवति। एते शब्दाः, एतानि वाक्यानि च येषां व्यावहारिकता नास्ति, व्यवहारकुशलता नास्ति, तेषां कृते एतत् सर्वं नवीनं भासेत। अन्यथा वयम् एतत् सर्वं वदामः एव। एतत् सर्वं नवीनवाक्यानि किमपि नास्ति अत्र। यदा भवन्तः रेग्युलर् संस्कृतेन वार्तालापं कुर्वन्ति एतत् सर्वम् अस्माकं सामान्यव्यवहारे भवत्येव। अत्र किमपि विशिष्टव्यवहारः, काव्यप्रयोगः इति किमपि नास्ति। पूरकारकप्रकरणं सर्वं व्यावहारिकम्। इत्थम्भूतलक्षणे इति अग्रिमं सूत्रम्। इत्थम्भूतलक्षणे इति। इत्थम्भूतलक्षणे इत्यत्र किं किं भवति? तत्र एवमस्ति, किञ्चित् तस्य वयं पदानां विग्रहम् इत्यादिकं पश्यामः। इत्थम्भूतलक्षणे तत्र सूत्रं तु एकपदं सूत्रमस्ति। इत्थम्भूतलक्षणे इति एकमेव पदमस्ति तत्र। इत्थम्भूतलक्षणे इति एकपदं सूत्रं। तत्र पुनः किं किमस्ति? तत्र इत्थम्भूतलक्षणे इत्यस्य विग्रहवाक्यं प्रथमं पश्यामः वयम्। इत्थम् इति शब्दः अस्ति, प्रसिद्धमस्ति। इत्थम् इति शब्दस्य कः अर्थः? इत्थम् इत्युक्ते अयं प्रकारः इत्यर्थः। इत्थम् इत्युक्ते अयं प्रकारः। इत्थं तं भूतः, तं प्रकारं प्राप्तवान् इति। तं भूतः इत्यर्थे प्राप्तः। तं भूतः इत्युक्ते प्राप्तः इत्यर्थः। इत्युक्ते किमस्ति? अयं प्रकारः इत्थं तं प्राप्तः, तं भूतः प्राप्तः। तर्हि एकैकस्य वाक्यस्य पश्यतु। इत्थम् इत्यस्य अर्थः अस्ति अयं प्रकारः, अयं प्रकारः इति। पश्यतु, एकैकं वदामि। अयं प्रकारः, अयम् इति भवन्तः लेखितुं शक्नुवन्ति इति मन्ये। मम लेखनस्य आवश्यकता अस्ति इति अहं न पश्यामि। अयं, तथापि एकवारं वदामि, प्रकारः। अयं प्रकारः किं भवति? अयं प्रकारः माने इत्थम्, इत्थम् इति भवति। अयं प्रकारः इत्थम् इति भवति। इदानीं पश्यतु, तं भूतः इति भवति। तं भूतः इत्यर्थे, तं भूतः इत्यर्थे किं भवति? तं भूतः इति प्राप्तः इत्यर्थः। अर्थात् ताम् अवस्थां प्राप्तवान् इत्यर्थः प्राप्तः। तर्हि इदानीं पश्यतु, अयम् इदं प्रकारं प्राप्तवान् इति इत्थं भूतः इति भवति। इत्थं भूतः तं प्रकारं प्राप्तः इत्थं भूतः इति। तं भूतः इति इत्थं भूतः। इदानीं वाक्यस्य एतद् इत्थं भूतः इति तं प्रकारं प्राप्तः अथवा तं प्रकारं भूतः इत्थं भूतः इति तस्य अस्ति। इत्थं भूतः। इत्थं लक्षणम् इत्यस्य कः अर्थः अस्ति? लक्षणम् इत्युक्ते किं भवति? लक्ष्यते, लक्ष्यते अनेन, अनेन किं भवति इति लक्षणम् इति अस्ति। लक्षणम् इति अस्ति। पश्यतु, तर्हि इदानीम् अभवत्। इदानीं सर्वशब्दाः आताः। इत्थमस्ति, भूतः अस्ति, लक्षणमस्ति। तर्हि लक्ष्यते अनेन इति लक्षणम्। इत्थं भूतस्य लक्षणम् इत्थं भूतलक्षणम् इति अस्ति। इत्थं भूतस्य लक्षणम् इत्थं भूतलक्षणम्। इदानीं तत्र तस्मिन् इत्यर्थे इत्थं भूतलक्षणे इति भवति। तत्र तस्मिन् इति सप्तमी एकवचनं, षष्ठी तत्पुरुषसमासः। इत्थं भूतस्य लक्षणम् इत्थं भूतलक्षणम्
इत्थम्भूतस्य लक्षणम् इत्थम्भूतलक्षणं तस्मिन् इति सप्तमी एकवचनम् इत्थम्भूतलक्षणे इति भवति रैट्। तर्हि तत्र एवमस्ति कुयि कमपि कमपि चिह्नं भवति, किमपि तत्र चिह्नेन कस्यचित् किं भवति, कस्यचित् किं वदामः, कस्यचित् परिचयः भवति। यदा वयं जानीमः टिपिकल् टिपिकल् तत्र ड्रेस्सिङ्ग्स् भवन्ति, अटर्स् भवन्ति, यदा कदाचित् शरीरे किं वदामः, यदा इदानीं विश्वामित्रः इति वयं वदामः। विश्वामित्रः इत्युक्ते अस्माकं मनसि एकं चित्रम् आगच्छति रैट्। तत् किं चित्रमस्ति, तस्य तस्य सम्यक् बिल्ड् भवति, यदा तस्य किं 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 वदामः, श्मश्रवः भवन्ति, अनन्तरं केशाः एवं भवन्ति, जटा भवति, एतत् सर्वं भवति। एतत् सर्वं विश्वामित्रः इत्युच्यते, तस्य एकं लक्षणम् इत्युक्ते तद् मुनिलक्षणम् इत्युक्ते तद् भवति। यदा एकैकस्य एकैकस्य एकचिह्नं भवति, एकैकस्य अवगमने अथवा किञ्चित् प्रसिद्ध एवं एतत् दृष्ट्वा तस्य एतत् दृश्यते, किञ्चित् किञ्चित् एकप्रकारस्य ड्रेस्सिङ्ग् कृत्वा गच्छति, तर्हि वयं वदामि अयं वेषेण अयम् एषः, एकैकस्य धर्मानुसारं वेषः भवति, तद् धर्मानुसारं वेषः भवति, तद्वेषं दृष्ट्वा वयम् अवगन्तुं शक्नुमः एषः एतद् धर्मीयः। तर्हि तत्र किं भवति, तस्य ड्रेस् वा भवतु अथवा तस्य तस्य शरीरे यदा यदा जडादिकं भवतु, तत्सर्वं कस्यचित् ज्ञापकं भवति, अर्थात् तेन किमपि ज्ञाप्यते। तदेव वस्तुतः एकस्य प्रकारं दर्शयति तत्र। अर्थात् यदा उदाहरणेन वयम् अवगन्तुं शक्नुमः, जटाभिः तापसः इति तत्र एकम् उदाहरणमस्ति। जटाभिः तापसः इत्यत्र किं भवति, जटाज्ञाप्य तापसत्वविशिष्ट व्यक्तिविशेषः इत्यर्थः। तत्र किमस्ति पश्यतु, अत्र कञ्चित् प्रकारं प्राप्तस्य लक्षणे तृतीया स्यात्, अर्थात् एकः कमपि प्रकारं प्राप्तवान्, तत् तापसः वा भवतु अन्यत् किमपि वा भवतु। यदा यदा उदाहरणाय यदा पश्यतु, एतत् पुरातनकालस्य यदा कमण्डलुपाणिः, कमण्डलुपाणिः, कमण्डलुपाणिः छात्रः, कमण्डलुपाणिः छात्रः किमर्थं, पुरातनकालस्य तस्य लक्षणमस्ति। इदानीम् इदानीं किमस्ति, इदानीं तु वक्तुं न शक्यते छात्रलक्षणं किमस्ति इति, अहं न जानामि, कदाचित् मोबैल् पाणिः स्यात्, इदानीं मोबैल् पाणिः छात्रः स्यात् यदा इति स्यात्, अहं न जानामि, तद् एकैककालखण्डे तस्य परिवर्तनं भवति। यदा पुरातनकाले तु किम् आसीत्, कमण्डलुपाणिः आसीत्, यदा ब्रह्मचारिणः सर्वेषाम् हस्ते एकः कमण्डलु भवति, तत् स्वीकृत्य ते भिक्षाटनं करोति अथवा तत्सर्वं तेषां चलति स्म। सो कमण्डलुपाणि छात्रः, एवं तदेकं लक्षणमस्ति। यदा यदा अन्यदपि अहं वदामि, यदा यदा केवलम् एतत् नास्ति, यदा वेषेण साधुः, वेषेण साधुः एकः, तस्य अटैर् वस्त्राणि तादृशानि भवन्ति, तर्हि वयं दृष्टवान् एषः साधुः अस्ति, साधुसन्त एषः अस्ति इति अवगन्तुं शक्यते। कमण्डलुना छात्रः, एकः हलधारी गच्छति, हलः हलं स्वीकृत्य कश्चन गच्छति, तर्हि तदेपि एकम् एकं लक्षणमस्ति। किं लक्षणमस्ति, एषः कञ्चित् प्रकारं प्राप्तवान्। किं प्रकारं प्राप्तवान्, एषः कृषीवलः, हलेन हलेन कृषकः, हलेन कृषकः, तत्र हलम् अस्ति किमस्ति, तस्य प्रकारं दर्शयति, सः कृषकः। कमण्डलुः अपरं प्रकारं दर्शयति, एषः छात्रः। यज्ञोपवीतेन ब्राह्मणः, कस्यचित् यज्ञोपवीतः दृश्यते, तर्हि यज्ञोपवीतं दृश्यते, यज्ञोपवीतः दृश्यते, तर्हि वयं किम् अवगन्तुं शक्नुमः, अयं ब्राह्मणः। तर्हि एवमेव शिखया द्विजः, शिखया द्विजः, शिखा अस्ति, शिखा अस्ति, तर्हि शिखा अस्ति चेत् वयम् अवगन्तुं शक्नुमः, अरे शिखा अस्ति एतस्य, एषः द्विजः। एकः दण्डं स्वीकृत्य एवं गच्छति, तर्हि वयं किं वक्तुं शक्नुमः, दण्डेन परिव्राजकः, दण्डेन परिव्राजकः, एवं भवति। तत्र एकः एतत् सम्यक् भवति वा न जानामि, पत्न्या सह गच्छति, तर्हि पत्न्या गृहस्थः, अन्यस्य पत्नी न स्यात्, पत्न्या गृहस्थः इति कदाचित् न जानामि, तर्हि पत्न्या इति स्वपत्न्या सह गच्छति इति अवगच्छति, गृहस्थः इति, तत्र पत्न्या गृहस्थः।
पुत्रेण सह गच्छति एकः, तर्हि किम् अवगच्छति? पुत्रः अस्ति एतस्य, मम पुत्रः पुत्रेण पिता इति। तर्हि एवम् एकैकस्य एकः प्रकारः एषः, कञ्चित् प्रकारं प्राप्तवान् सः, तदेव अयं तं भूतः इति, इत्थं भूतः। तत्र पिता इति एकः प्रकारः, एक अवस्था, प्रकारं प्राप्तः तं भूतः, अथवा सन्यासी, अथवा तापसः, अथवा साधुः, अथवा गृहस्थः, अथवा द्विजः, छात्रः, इदानीं बहूनि उदाहरणानि अहम् उक्तवान्। तत्र सर्वत्र एकैकस्य एकैकप्रकारः अस्ति, तत्र तं प्रकारं प्राप्तवान् इति तद् केनचित् लक्षणेन ज्ञाप्यते। यथा तत्र किमस्ति? द्विजत्वम् इति एकः प्रकारः, तत्र शिखा इति तस्य लक्षणं, तापसः इति कश्चन प्रकारः, तस्य लक्षणं जटा, छात्रः इति एकः प्रकारः, अवस्था, तस्य लक्षणं कमण्डलुः, पिता इति एकः प्रकारः, अवस्था, तस्य लक्षणं पुत्रः। एवम् अत्र कञ्चित् प्रकारं प्राप्तस्य लक्षणे, लक्षणे इत्युक्ते जटा वा भवतु, कमण्डलु वा भवतु, अथवा पुत्रः वा भवतु, अथवा शिखा वा भवतु, अथवा दण्डः वा भवतु, अथवा हलः वा भवतु, यत्किमपि मया उक्त लक्षणं, लक्षणे तस्मात् लक्षणवाचकशब्दात् तृतीया भवति। यदा भवन्तः लक्षणेन प्रकारं द्योतयति, बोधयति, तर्हि लक्षणवाचकशब्दात् तृतीया भवति इति सूत्रस्य अर्थः। जटाभिः तापसः इति उदाहरणम्। अत्र जटा इति किमस्ति? लक्षणमस्ति अथवा ज्ञापकमस्ति। तर्हि जटया ज्ञाप्यत्। किं ज्ञापयति जटया? तापसत्वं दर्शयति। तर्हि तापसत्वेन विशिष्टः व्यक्तिविशेषः इति अर्थः तस्य। जटा ज्ञाप्य, अथ जटा अत्र ज्ञापकमस्ति, तत् स्पष्टं करणीयं। जटा ज्ञापकं, कस्य ज्ञापकमस्ति? जटा तापसत्वस्य ज्ञापकमस्ति। तस्मात् किं कर्तव्यं भवति? शाब्दबोधः कथं भवति? जटा ज्ञाप्य तापसत्वविशिष्टः इत्यर्थः। यदि कमण्डलुपाणि छात्रः इति भवति, तर्हि कथं भवति? कमण्डलु ज्ञाप्य छात्रत्वविशिष्टः इत्यर्थः। एवम् अपरम् उदाहरणं, शिखया द्विजः। कथं शाब्दबोधः भवति? शिखा ज्ञाप्य द्विजत्वविशिष्टः इत्यर्थः। एकमपि दृष्ट्वा, हलेन कृषकः कथं भवति? हल ज्ञाप्य कृषकत्वविशिष्टः व्यक्तिविशेषः इत्यर्थः। तर्हि तत्र लक्षणं हलः, तस्मात् तृतीया हलेन। कमण्डलु लक्षणं, तस्मात् तृतीया कमण्डलुना छात्रः। वेषेण साधुः, वेषज्ञाप्य साधुत्वविशिष्टः इत्यर्थः। अहं पश्यामि एतावत् उदाहरणानि एतस्य पर्याप्तानि इति मन्ये। तर्हि विषयः अवगतः स्यात्। इत्थं भूत लक्षणे इति अस्ति। तत्र एवमस्ति। एतत् सर्वम् इदानीं प्रतिपादितम्। इदानीं विशेषतया अत्र किमपि वक्तव्यं नास्ति। तर्हि तृतीया भवति चेत् तत्र जडाभिः इति भिस्प्रत्ययान्तः शब्दः। जडाभित्तापसः, तपः अस्य अस्ति इति तापसः। तत्र उदाहरणस्य किञ्चित् विवरणं दत्तमस्ति। वस्तुतः अत्र एतत् जडाज्ञाप्य इति मया प्रतिपादितम्। इदानीं वयम् अग्रे गच्छामः। अग्रिमविषयः सप्ज्ञो अन्यतरस्यां कर्मणि इति अग्रिमं सूत्रं। सप्ज्ञो अन्यतरस्यां कर्मणि इति अग्रिमं सूत्रम्। तत्र एवमस्ति। सूत्रस्य विवरणं पश्यामः वयं। तत्र सूत्रस्य एकक्षणं। सप्ज्ञो अन्यतरस्यां कर्मणि इति तत्र सप्ज्ञः
अन्यतरस्यां कर्मणि इति तत्र त्रिपदं सूत्रम्। संज्ञः अन्यतरस्यां कर्मणि इति त्रिपदं सूत्रमस्ति। संज्ञः इति शब्दः अस्ति तत्र। संज्ञः इत्युक्ते समपूर्वक ज्ञाधातोः विवरणम् अस्ति। समपूर्वक ज्ञाधातुः अस्ति तत्र संज्ञा इति उच्यते। तत्र अन्य संज्ञा इति नतः कोऽपि अर्थः नास्ति। तत्र समपूर्वक कः धातुः भवति? ज्ञाधातुः। ज्ञाधातुः तत्र समपूर्वक ज्ञाधातुः अस्ति। तस्मात् तत्र शब्दः संज्ञा इति। समपूर्वक ज्ञाधातुः तत्र एवमस्ति संज्ञः इति। तस्य संज्ञः इत्यस्य तत्र किं भवति? षष्ठी एकवचनं। समपूर्वक ज्ञाधातोः इत्यर्थः भवति तस्य। षष्ठी एकवचनम्। अन्यतरस्याम् इति अस्ति। अन्यतरस्याम् इति वैकल्पिकं तत्र सप्तमी एकवचनं। कर्मणि इति सप्तमी एकवचनं कर्मणि इति। एवं संज्ञः अन्यतरस्यां कर्मणि इति त्रिपदं सूत्रं तत्र भवति। तत्र किमस्ति? तत्र कर्मार्थे विकल्पेन तत्र तृतीया विधीयते पुनः। तत्र किमस्ति? सम उपसर्गपूर्वक ज्ञाधातोः समपूर्वस्य जानातेः इति। समपूर्वस्य जानातेः इत्युक्ते एतत् पश्यतु। समपूर्वस्य जानातेः इत्युक्ते सम उपसर्गपूर्वक ज्ञाधातोः कर्मणि। कर्मणि तत्र किं भवति? तृतीया वा स्यात्। कर्मणि कारके द्वितीयायां प्राप्तायाम् अन्यतरस्याम् इति तृतीया विभक्तिः भवति। विकल्पेन तत्र तृतीया विभक्तिः भवति। कुत्र? कर्मार्थे। अर्थात कर्मणः तृतीया विभक्ति विधीयते। संपूर्वक जानातेः कर्मणि कारके द्वितीयायां प्राप्तायां तत्र किं भवति? अन्यतरस्याम्। अन्यतरस्याम् इति विकल्पेन तृतीया विभक्तिर्भवति इति अस्ति तत्र। संपूर्वकस्य जानातेः कर्मणि तृतीया वा स्यात् इति सूत्रार्थः। तत्र केवलं एतत् किञ्चित् कश्चन विशेषनियमः केवलम् अस्य कृते अस्ति। अर्थात् कस्य कृते? सम उपसर्गपूर्वक ज्ञाधातोः प्रयोगे भवति। तत्र एवमस्ति। जानाति इति अस्ति। सम यदि उपसर्गः भवति तर्हि तत्र तस्य आत्मनेपदं भवति संजानीते इति तत्र प्रयोगः भवति। संजानीते इति। कारणं तत्र नियमः एवमस्ति। सम उपसर्गपूर्वक ज्ञाधातोः तत्र संप्रतिभ्याम् अनाध्याने इति अस्ति। सूत्रमस्ति। संप्रतिभ्याम् अनाध्याने इति तत्र सूत्रं। किमर्थं नायति? एतत् सूत्रमस्ति। भवन्तः अत्र द्रष्टुं शक्नुवन्ति। एतत् सूत्रमस्ति संप्रतिभ्याम् अनाध्याने इति सूत्रम्। एतदेव तत्र एवमस्ति। आत्मनेपदप्रकरणम् इति प्रकरणे भवति एतत् सूत्रं। वस्तुतः परस्मैपदधातु जानाति इति तस्य सम् इति उपसर्ग प्रति इति उपसर्गद्वये योगे सम् इति उपसर्गे संजानाति संजानीते प्रतिजानीते इति तत्र भवति। तत्र कस्मिन्? अनाध्याने इति अस्ति। तत्र पश्यतु। सम प्रति इत्येवं पूर्वात् जानातेः अनाध्याने वर्तमानात् आत्मनेपदं भवति। आध्यानं नाम उत्कण्ठया स्मरणम्। उत्कण्ठया स्मरणम्। अनाध्यानं नाम किं भवति? अनाध्यानं नाम तत्र सामान्यतः उत्कण्ठया स्मरणम् आध्यानम्। अनाध्यानम् इत्युक्ते सामान्यध्यानं, सामान्यं स्मरणं, तद् अनाध्यानमिति। तत्र यदि उत्कण्ठापूर्वकं स्मरति चेत् तत्र किं भवति? आध्यानं भवति। न आध्यानम् अनाध्यानम् इति अस्ति। तर्हि तस्मिन् अर्थे सम उपसर्गपूर्वक ज्ञाधातु
प्रति उपसर्गपूर्वक ज्ञाधातु एतस्य किं भवति तत्र आत्मनेपदं भवति इति नियमः अस्ति। आत्मनेपदनियमः, आत्मनेपदप्रकरणं भवन्तः द्रष्टुं शक्नुवन्ति। तत्र एतद्विवरणम् अस्ति। बहूनाम् एवं परस्मैपदधातूनां कुत्रचित् उपसर्गयोगे अथवा किञ्चित् विशिष्टेषु अर्थेषु तत्र आत्मनेपदप्रयोगः भवति। आत्मनेपदधातूनां वैस् वर्सा एवमपि भवितुमर्हति, परस्मैपदप्रयोगः अपि भवति। अत्र सिद्धान्तकौमुद्याम् आत्मनेपदप्रकरणम् अनन्तरं परस्मैपदप्रकरणम् इति प्रकरणद्वयमस्ति। ततः भवन्तः एतत् अवगन्तुं शक्नुवन्ति। तर्हि एवमस्ति। इदानीं पश्यामः, एतस्य उदाहरणं पश्यतु। सम्पूर्वस्य जानातेः कर्मणि तत्र किं भवति, तृतीया वा स्यात् इति उक्तं। तर्हि तत्र एवमस्ति, पश्यतु। अत्र पित्रा पितरं वा संजानीते इति अस्ति। पित्रा पितरं वा संजानीते इति, संजानीते इति सम्यक् जानीते इत्यर्थः, सम्यक् जानीते इत्यर्थः तत्र दत्तमस्ति। भवन्तः पश्यन्तु, सम्प्रतिभ्यामनाध्याने इति तत्र आत्मनेपदं। द्वितीया अपवादोऽयं तृतीया विकल्पः, अर्थात् द्वितीया विभक्तेः अपवादः अस्ति। तत्र वस्तुतः ईप्सिततमः अस्ति। संजानीते इति क्रियायाः ईप्सिततमः फलाश्रयः अस्ति तत्र पिता। पुत्रः पितरं संजानीते इति अस्ति। पुत्रः पितरं बालकः पितरं संजानीते इति अस्ति। बालकः कर्ता, संजानीते इति क्रिया। संजानीते इति क्रियायाः व्यापाराश्रयः बालः, फलाश्रयः पिता। फलाश्रयः कर्म, कर्तुरीप्सवं कर्म इति कर्मसंज्ञा भवति तत्र। परन्तु तत्र कर्मणि तृतीया विधीयते, कर्मणि तृतीया विधीयते। कर्मणि तृतीया विधीयते इत्यनेन किं भवति, बालकः पित्रा संजानीते इति वाक्यं भवति। बालकः पित्रा संजानीते इति एकं वाक्यम्, अथवा वैकल्पिकनियमः। अन्यथा किं भवति, बालकः पितरं संजानीते इति वाक्यं भवति। एवं वाक्यद्वयं तत्र बालकः पित्रा संजानीते इत्यपि भवति, बालकः पितरं संजानीते इत्यपि। भाषाशैली अस्ति अत्र, भाषाशैली अस्ति। एकक्षणम्। तर्हि एषा एका भाषाशैली, तद् एकैकभाषायाः वैशिष्ट्यं तत्र। अग्रे गच्छामः वयम्, अग्रे गच्छामः। एतत् सम्पूर्वस्य जानातेः कर्मणि तृतीया वा स्यात् इति सूत्रार्थः, वैकल्पिकः नियमः। तेन कारणेन पित्रा पितरं वा संजानीते इति अत्र उदाहरणं। वाक्यद्वयमस्ति। बालकः इति कर्तृपदं वयं स्वीकुर्मः। बालकः पित्रा संजानीते इति तृतीया। अनन्तरं बालकः पितरं संजानीते इति, यदि तृतीया विभक्ति अभावपक्षे कर्मणि द्वितीया इति तत्र द्वितीया विभक्ति भवति। कर्मणि द्वितीया इति द्वितीया विभक्ति भवति, पितरं संजानीते इति भवति। तर्हि पित्रा संजानीते इत्यपि रूपमस्ति, वाक्यं भवति पितरं संजानीते इत्यपि भवति इति। एतावत् सप्तन्योन्यतरस्याम् इति सूत्रम् अत्र सम्बन्धं भवति। अग्रिमं सूत्रमस्ति हेतौ इति अस्ति सूत्रम्। हेतौ इति सूत्रं किञ्चित् दीर्घं सूत्रमस्ति, एतस्य विवरणमपि किञ्चित् दीर्घमस्ति। तत्र पश्यामः वयम्। हेतौ इति एकपदं सूत्रम्, एकपदं सूत्रमस्ति। एकं पदमेव अस्ति सूत्रे, परन्तु सूत्रस्य विवरणं नाम बहु दीर्घमस्ति। पदं सूत्रं तु बहु अल्पं लघुसूत्रमस्ति, केवलं तत्र वर्णचतुष्टयमेव तत्र दृश्यते हेतौ इति।
तत्र पश्यतु, हेतौ इति सूत्रं तृतीया इति अनुवर्तते। सूत्रार्थः अपि सरलः। हेत्वर्थे तृतीया स्यात् इति उक्तमस्ति। किमस्ति? हेत्वर्थे तृतीया स्यात् इति उक्तमस्ति। दृष्ट्वा बहु सरलं सूत्रम्, अत्यन्तं सरलमस्ति। परन्तु अत्र कश्चन विषयः चर्चनीयः अस्ति। कारणं हेतुः नाम किमस्ति? हेतुः नाम कः इति एकः महान् चर्चाविषयः अत्र अस्ति। हेत्वर्थे हेत्वर्थे तृतीया स्यात् इति सूत्रस्य अर्थः। हेत्वर्थे तृतीया स्यात् इत्युक्ते कः? हेतौ इति सप्तम्यन्तम् एकपदं सूत्रं, कर्तृकरणयोस्तृतीया इति तृतीया इति हेतुवाचकशब्दात् कस्मिंश्चित् वाक्ये यः हेतुवाचकः भवति, हेतुवाचकः भवति कारणम् इति। हेतु नाम कारणम् इत्यर्थः। हेतुवाचकः शब्दः भवति, तत्र किं भवति? हेतुवाचकशब्दस्य हेतुवाचकशब्दात् तृतीया विभक्ति भवति इति अस्ति। तत्र एवं सामान्यतः सूत्रार्थः। इदानीं वयं पश्यामः, हेतु इत्यस्य कः अर्थः इति अस्माभिः चिन्तनीयमस्ति। अत्र एवमस्ति, करणार्थे तृतीया विभक्ति तु अस्ति एव। करणार्थम् एकया दृष्ट्या हेतु इत्युक्ते करणमेव। करणार्थे तृतीया विभक्ति अत्र विहिता अस्ति। तर्हि किमर्थम् इत्युक्ते तृतीया विभक्ति प्रकरणं करणार्थे एव चलति। पुनः हेतौ इति शब्दस्य इति पुनः विधानं तत्र एकं विषयं दर्शयति। तद् एवमस्ति, कारणं किञ्चित् भिन्नमस्ति, हेतु भिन्नमस्ति इति तत्र दर्शयति। अर्थात् अन्यथा एतयोः द्वयोः तत्र विशेषतया तत्र एतस्य करणस्य आवश्यकता नासीत्। तत्र एवमस्ति, हेतुः इत्युक्ते तत्र किम् अस्ति इति अस्माभिः अत्र चर्चनीयमस्ति। हेतुः नाम किम्? कारणम् अत्र तदेव तत्रापि पुनः वयं चर्चां कुर्मः। हेतुः इत्यस्य करणं हेतुः इति समानमिव दृश्यते, परन्तु करणविषयः प्रतिपाद्यते, पुनः स हेतुः इति पुनः प्रतिपादनं वस्तुतः एतयोर्मध्ये भेदः अस्ति इति तु दर्शयत्येव। एतद्विहाय शास्त्रे एकत्र तत्प्रयोजकः हेतुः इत्यपि तत्र विहितमस्ति। तत्प्रयोजकः हेतुः इत्यपि शास्त्रे विहितमस्ति। सः हेतुः वा अत्रत्य विषयः, तत्प्रयोजको हेतुः इति वा अत्र विषयः इति प्रश्नः। तर्हि तत्र तत्प्रयोजको हेतुः इति विषयः तु अत्र न भवति। किमर्थं न भवति? तत्प्रयोजको हेतुः इत्यस्य प्रयोजकार्थकहेतोः कर्तृसंज्ञा अस्ति। प्रयोजकार्थकहेतोः कर्तृसंज्ञा भवति। कर्तृसंज्ञा भवति इति कृत्वा तस्मात् कर्तृतृतीया भवत्येव, कर्तृकरणयोस्तृतीया इति। कारणं तत् प्रयोजकार्थे तत्र कर्तृत्वं भवति एव। प्रयोजकः यदा वयं तत्र दृष्टवन्तः, कुत्र यदा गतिबुद्धिप्रत्यवसानार्थ इत्यत्र वयं सर्वत्र दृष्टवन्तः, प्रयोजककर्ता इत्यादिकं वयं दृष्टवन्तः। तस्मात् भवन्तः जानन्ति तत्। अर्थात् तत्र तत्प्रयोजको हेतुश्च इत्यत्र हेतुः यद् भवति सः तत्र यदा तत्र यः हेतुः भवति तत्र कर्तृतृतीया भवति। सः हेतुः अत्र नास्ति। तत्प्रयोजको हेतुः इति हेतुरपि अत्र नास्ति। तर्हि पुनः कः हेतुः इति प्रश्नः। तत्र हेतुः नाम, तत्र सरलरूपेण वदामः, हेतुः नाम किमस्ति? कारणम् इति अस्ति। हेतुः नाम कारणम्। तर्हि कारणम् इति भवन्तः वदन्ति, तर्हि तस्य वैशिष्ट्यं किमस्ति इति तत्र विषयः। तत्र कारणम् इति उच्यते, तर्हि तत्रापि विषयः अस्ति। यदि हेतुः कारणम् इति उच्यते तर्हि
कथं हेतुः करणात् भिन्नं भवति? करणमपि एकया दृष्ट्या कारणमेव अस्ति खलु, तदपि एकया दृष्ट्या कारणमेव भवति। यदा रामेण बाणेन हतो बाली, रामेण बाणेन हतो बाली इत्यत्र बालिनः बालिनः वधस्य एकया दृष्ट्या कारणं किं भवति? बाणः एव। तर्हि कारणं बाणः एव भवति तत्र, तदेव करणम् इत्युच्यते। तत्रैव तदेव रामेण बाणेन हतो बाली इत्यस्य बाणस्य कारणत्वेन खलु प्राणवियोगः सञ्जायमानः। तर्हि किं भवति तत्र हेतुः करणात् भिन्नम् इति उच्यते इति प्रश्नः। तर्हि तस्मात् तत्र कर्तृकरणयोः तृतीये सिद्धायां सत्यां किम् अनेन हेतुः इति सूत्रेण? अर्थात् हेतुः यदि करणमित्येव अस्ति, हेतुः करणमित्येव अस्ति, तर्हि कर्तृकरणयोः तृतीया इति सूत्रेणैव तृतीया भवति। यदि कर्तृकरणयोः तृतीया इति सूत्रेणैव तृतीया विभक्ति भवति चेत् पुनः हेतौ इति विशेषसूत्रं कृत्वा आचार्यः किमर्थं तत्र तृतीया विभक्ति विधानं करोति इति अस्माकं मूलः प्रश्नः। तस्मात् अस्माभिः किं करणीयं भवति? करणस्य डेफिनिशन् अपि करणीयं भवति, हेतोः डेफिनिशन् अपि करणीयं भवति। एतयोः द्वयोः भिन्नं भिन्नं लक्षणम् अस्माभिः दर्शनीयं भवति, अन्यथा समानमेव भवति। समानं भवति चेत् कर्तृकरणयोः तृतीया इति सूत्रम् अलम्, तत्र पुनः एतौ इति सूत्रस्य आवश्यकता नास्ति। सो क्लियर् अस्ति किं? करणं भिन्नं, हेतुः भिन्नः। तर्हि किं नाम करणं, करणत्वं नाम किं, हेतुत्वं नाम किम् इति पृथक् तत्र कैटेगराइज करणीयं भवति। अर्थात् द्वयोः अपि पृथक् पृथक् लक्षणम् अस्माभिः करणीयं भवति। तर्हि तत्र वयं पश्यामः कथं तस्य लक्षणं शास्त्रग्रन्थेषु प्रतिपादितमस्ति इति भवतां पुस्तके अस्ति। तत्र किमस्ति? तत्र पश्यामः हेतुकरणयोः इति आक्षेपे विहिते तन्निराकरोति हेतुकरणयोः। तत्र हेतुः नाम किमिति पृष्टे उत्तरमिदं। तत्र किमस्ति? एतद् भवतां पुस्तके अस्ति। किं भवति? हेतुः नाम द्रव्यादिसाधारणं निर्व्यापारसाधारणं च इति तस्य लक्षणं। किमस्ति? द्रव्यादिसाधारणं निर्व्यापारसाधारणं च इति। तस्य किञ्चित् इतोपि विवरणं करणीयं भवति। अर्थात् निर्व्यापारसाधारणम् इत्युक्ते तत्र तस्य डेफिनिशन् एवं भवति, यः हेतुः व्यापारः भवति खलु। अत्र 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 किञ्चित् इतोपि विवरणं करिष्यामि, तदनन्तरं तत्र गच्छामि। द्रव्यादि इति प्रयोगः अस्ति तत्र। एतद् अनन्तरं वयं चर्चां कुर्मः। एतत् सामान्यं डेफिनिशन् द्वयं तत्र दत्तमस्ति भवतां पुस्तके। करणं नाम क्रियामात्रविषयं व्यापारनियतं च इति तस्य लक्षणम्। एतयोः द्वयोः अपि लक्षणयोः अस्माभिः चर्चा करणीया अस्ति। तर्हि एतत् स्पष्टं। हेतुः नाम द्रव्यादिसाधारणं निर्व्यापारसाधारणं च, करणं नाम क्रियामात्रविषयं व्यापारनियतं च इति द्वयोः लक्षणमस्ति। पश्यामः वयं। हेतुः द्रव्यादिसाधारणं निर्व्यापारसाधारणं च हेतुत्वम् इति तस्य लक्षणमस्ति। द्रव्यादिसाधारणं, द्रव्यादि इति प्रयोगः अस्ति। आदिपदेन गुणक्रिये विवक्षिते। द्रव्य गुण कर्म, द्रव्य गुण कर्म इति त्रयमस्ति। यदा वैशेषिकानां मते तत्र सप्तपदार्थाः भवन्ति। द्रव्यगुणकर्म विशेष सामान्य इति समवाय इति तत्र सप्तपदार्थाः भवन्ति, विशेषाभावाः इति तत्र सप्तपदार्थाः भवन्ति। तत्र प्रथमं त्रयं द्रव्य गुण कर्म, द्रव्य गुण कर्म, एतेषां त्रयाणामपि साधकं भवति हेतुः। द्रव्यस्यापि साधकं भवति हेतुः, द्रव्यस्य साधकं हेतुः भवति, गुणस्य साधकं हेतुः भवति, क्रियायाः साधकमपि हेतुः भवति। क्रियायाः साधकमपि हेतुः भवति। तर्हि तत्र साधकतमं करणमिति उक्तं। परन्तु एतेषां विषये केषां विषये? द्रव्य
गुण कर्म कर्म इत्युक्ते अत्र क्रिया इत्यर्थः आकुञ्चनं प्रसरणम् इत्यादिकं भवन्तः जानन्ति ये तर्कसङ्ग्रहं पठितवन्तः ते जानन्ति तत्र किं कर्मणः तत्र भेदः भेदान् ते जानन्ति तत्र एवमस्ति किं किमस्ति तत्र प्रथम द्रव्यस्य साधकं हेतुः भवति गुणस्य साधकं हेतुः भवति अनन्तरं क्रियायाः साधकमपि हेतुः भवति केवलं क्रियासाधकं भवति तत्तु भिन्नं तत्तु करणं भवति तत्तु अनन्तरं पश्यामः वयं केवलं क्रियासाधकं भवति तत्तु क्रियायाः विषये एव तत्र डेफिनिशन् द्वयमस्ति अर्थात् तत्र इदानीम् एतस्य लक्षणं किं भवति हेतुः नाम व्यापारे व्यापारेण सह अस्ति नास्ति तद् हेतुः भवति तत्र पश्यामः तदेवं पश्यतु निर्व्यापार साधारणत्वं नाम तत्र किमस्ति द्रव्यादिसाधारणम् इति अहम् उक्तवान् द्रव्यादीनां साधकं भवति साधारणं भवति तत्र भवत्येव द्रव्याणाम् इति यदा द्रव्यस्य साधकं भवति हेतुः गुणस्य साधकं भवति हेतुः क्रियायाः साधकमपि भवति हेतुः इति द्रव्यादिसाधारणम् इति तस्य विवरणं तदनन्तरं पुनः द्वितीयं डेफिनिशन् अस्ति तत्र तेन सह लक्षणम् एकं निर्व्यापारसाधारणत्वं नाम एतस्य हेतोः व्यापाररहितत्वमपि भवति व्यापारसहितत्वमपि भवति तदेव निर्व्यापारसाधारणत्वम् इति कदाचित् हेतोः व्यापारः भवति क्रिया भवति कुत्रचित् कदाचित् हेतोः व्यापारः न भवति इति निर्व्यापारसाधारणत्वं नाम व्यापाररहितत्वम् अनन्तरं व्यापारसहितत्वं वा इति अस्ति तत्र तस्य एवमस्ति तर्हि इदानीं पश्यतु अत्र शब्दद्वयोः तत्र विवरणं मया कृतं किं किमस्ति द्रव्यादिसाधारणं नाम द्रव्यादिषु साधकरूपेण वर्तते द्रव्यादिषु इत्युक्ते द्रव्य गुण कर्म तत्र आदिपदेन गुणक्रिये विवक्षिते इत्युक्तं तदनन्तरं तत्र निर्व्यापारसाधारणम् इत्युक्ते तत्र व्यापाररहितत्वम् अनन्तरं व्यापारसहितत्वम् इति च उक्तं तत्र इदानीम् अग्रे गच्छामः वयं यदा द्रव्यं प्रति हेतु नाम किं भवति द्रव्यं प्रति हेतुम् उदाहरति द्रव्यं प्रति हेतु किमस्ति तत्र पश्यतु अत्र दण्डेन घटः इति भवतां पुस्तके तत्र उदाहरणम् अस्ति द्रव्यं प्रति हेतुः अहं करणविषये करणत्वं तु क्रियामात्रविषयं व्यापारनियतं च इति अस्ति तद् वयं पठितवन्तः तद् यदा यदा तत्र रामेण बाणेन हतो बाली इति तस्य उदाहरणमस्ति कारणं तत्र करणत्वमस्ति व्यापारनियतमस्ति तद् भवतु अनन्तरं चर्चां कुर्मः एतस्य पश्यतु दण्डेन घटः इति भवति कस्य समन्वयं कथं कुर्मः वयं यदा घटनिर्माणे दण्डस्य भूमिका अस्ति घटनिर्माणाय दण्डः अस्ति तद् भ्रामयति दण्डस्य भ्रमणेन तत्र घटनिर्माणे तत्र भवति तत्र किमस्ति तत्र दण्डः हेतुः अस्ति घटनिर्माणे तत्र किं भवति तत्र तस्य भूमिका अस्ति तत्र सः हेतुः अस्ति अनन्तरं तत्र निर्माणे व्यापारशीलः अपि अस्ति दण्डस्य व्यापारः अस्ति राइट दण्डस्य व्यापारः भवति खलु तर्हि अत्र दण्डेन इति अत्र हेतुः कुत्र दण्डेन इति हेतुः कस्य घटद्रव्यं प्रति दण्डः हेतुः घटद्रव्यं प्रति दण्डः हेतुः भवति तत्र द्रव्यजनकत्वमस्ति साधकत्वमस्ति द्रव्यस्य घटो नाम द्रव्यं तस्य जनकत्वमस्ति एतस्य दण्डस्य हेतोः तदपि व्यापारसहितः अस्ति तत्र व्यापारः अस्ति तत्र अपरं तु पश्यतु यदा पश्यतु दण्डेन घटः
जायते इति एतत् पूर्णं वाक्यं। दण्डेन घटः जायते इति अस्ति। तत्र कथं भवति? दण्डः अत्र हेतुः, घटः अत्र द्रव्यं, तर्हि द्रव्यं घटरूपद्रव्यं प्रति दण्डः हेतुः। घटरूपद्रव्यं प्रति दण्डः हेतुः इत्युक्ते घटद्रव्यस्य जनकता कुत्र अस्ति? किञ्चित् दण्डे अस्ति, साधकमस्ति। तत् घटद्रव्यस्य साधकमस्ति दण्डः। द्वितीयः विषयः तद् द्रव्यादिसाधारणम् इति द्रव्यसाधारणम् अभवत्। इदानीं लक्षणस्य द्रव्यसाधारणम् इति भागः जातः। द्वितीयः विषयः निर्व्यापारसाधारणम् इति अस्ति। निर्व्यापारसाधारणम् इत्युक्ते तत्र अस्ति व्यापारसहितं वा भवतु व्यापाररहितं वा भवतु। अत्र व्यापारः अस्ति वा न वा? अत्र व्यापारः अस्ति। कारणं कुलालः दण्डस्य भ्रामणेन दण्डं भ्रामयति। तत्र दण्डेन दण्डं भ्रामयति इति न, तत्र एक चक्रं भवति। तच्चक्रं केन भ्रामयति? दण्डेन भ्रामयति। तच्चक्रं दण्डेन भ्रामयति कुलालः, तस्मात् घटनिर्माणं भवति तत्र। तर्हि दण्डः व्यापारशीलः, अत्र व्यापारसहितः। तस्मात् इदम् उदाहरणं कीदृशमस्ति? दण्डेन घटः जायते इत्यत्र दण्डः हेतुः। तत्र हेतोः लक्षणमत्र अस्ति वा? सर्वम् अस्ति। कीदृशमस्ति? द्रव्यसाधारणमस्ति। अत्र द्रव्यस्य हेतुः अस्ति, द्रव्यसाधारणमस्ति, व्यापारसहितं च अस्ति। तर्हि द्रव्यादिसाधारणं व्यापारसहितं च अस्ति इति कृत्वा घटद्रव्यं प्रति दण्डः हेतुः इति अस्ति। दण्डः हेतुः इति अस्ति प्रथमम् उदाहरणम्। गुणं प्रति, यदा गुणं प्रति तत्र उदाहरणमस्ति, तत्र पुण्येन ब्रह्मवर्चसम् इति तत्र अपरम् एकम् उदाहरणं दत्तमस्ति। किमस्ति? गुणं प्रति, यदा ब्रह्मवर्चसम् इति एकः गुणः, एक अवस्था। ब्रह्मवर्चसम् इति एक अवस्थाविशेषः। तस्य कृते तत्र किमस्ति? पुण्यः, पुण्यमस्ति। तत् किमस्ति? तत् तत्र हेतुः भवति। ब्रह्मवर्चसं प्रति तत्र गुणः पुण्यं हेतुः भवति तस्य प्राप्ति। यदा इति एकम् उदाहरणं तत्र बालमनोरमायां दत्तमस्ति। अहम् अपरम् एकमपि वदामि। तत्र एवमस्ति, यदा एवं पश्यामः, तत्र क्रोधेन क्रोधेन रक्तः, क्रोधेन रक्तः इति एकम् अपरम् उदाहरणमपि पश्यतु। क्रोधेन रक्तः इत्यस्य तत्र किं भवति? गुणं प्रति तत्र हेतुः, गुणं प्रति हेतुः। रक्तः, रक्तः वर्णः, रक्तवर्णः अस्ति। रक्तवर्णः कश्चन गुणः। वर्णः तु गुणः भवति खलु। तत्र वर्णः इति रूप रस गन्ध स्पर्श इति भवन्तः जानन्ति, 24 गुणाः। तत्र रूपम् इति अस्ति इत्युक्ते वर्णः, रूपम् इति वर्णः, तत्र रूपं। तत्र पश्यतु, अत्र रक्तवर्णः अस्ति, क्रोधेन रक्तः। तत्र रक्तः इति गुणः, तत्र रक्तः इति गुणः अस्ति। तं प्रति, रक्तं प्रति तत्र रक्तवर्णतः मुखे, मुखे तस्य देवदत्तस्य मुखं क्रोधेन रक्तः, रक्तम् इति अस्ति। तर्हि तस्य कारणं किमस्ति? तत्र रक्तः इति तत्र गुणं, गुणः। तस्य हेतुः किमस्ति? रक्तवर्णतायाः हेतुः क्रोधः, रक्तवर्णतायाः हेतुः क्रोधः। तर्हि क्रोधेन रक्तः, क्रोधेन रक्तः इति भवति। तर्हि अत्र रक्तः गुणः अस्ति, रक्तः गुणः अस्ति, परन्तु अत्र गुणं प्रति क्रोधः हेतुः। एवं ब्रह्मवर्चसम् इति एक अवस्थाविशेषः, गुणः अस्ति, सः गुणः अस्ति। तर्हि तं गुणं प्रति पुण्यं तत्र हेतुः अस्ति। पुण्येन तत् भवति, पुण्येन तद् भवति। यदा क्रोधेन रक्तः भवति इव
पुण्येन ब्रह्मवर्चसम्। तत् तर्हि गुणं प्रति हेतुत्वम् अत्र अस्ति। अत्र पश्यतु, पुण्येन इति तत्र हेतुः, प्रति एतत् ब्रह्मवर्चसं, गुणः, तदनन्तरं गुणजनकत्वं, व्यापाररहितत्वम्। अत्र व्यापारः नास्ति, कारणं पुण्यमित्यस्य व्यापारः, पुण्यमिति भावः तत्त्वमस्ति, तत् व्यापाररहितं भवति, तस्य व्यापारः नास्ति, व्यापाररहितं भवति। तर्हि गुणं प्रति अत्र हेतुः अस्ति, ब्रह्मवर्चसगुणं प्रति तत्र पुण्यम् इति हेतुः, एतद् व्यापाररहितस्य गुणस्य उदाहरणमस्ति। तदनन्तरं पुनः क्रियां प्रति हेतुम् उपहरति। तद्भवतां पुस्तके तस्य उदाहरणमस्ति, पुण्येन दृष्टः हरिः इति अस्ति। पुण्येन दृष्टः हरिः इति पश्यतु, अत्र दर्शनक्रिया अस्ति। अत्र दर्शनक्रियां प्रति हेतु किमस्ति? दर्शनक्रियां प्रति हेतु किमस्ति? पुण्यमस्ति। दर्शनक्रियां प्रति हेतु पुण्यमस्ति। तर्हि अत्र किं भवति? क्रियाजनकत्वमस्ति, पुण्येन तद्दर्शनं भवति। हरिदर्शनं भक्तः भक्तेन पुण्येन हरिः दृष्टः। तर्हि तत्र दर्शनक्रियायाः तत्र किमस्ति? तत्र हेतुः पुण्यमस्ति। तर्हि अयमस्ति, पुण्येन दृष्टः हरिः इति अत्रापि व्यापाररहितत्वं। तर्हि यदा गुणं प्रति हेतु व्यापाररहितं, क्रियां प्रति हेतु व्यापाररहितं, द्रव्यं प्रति हेतु व्यापारसहितम् इति अस्ति। तर्हि एतत् उदाहरणत्रयं वयं दृष्टवन्तः। द्रव्यं प्रति हेतोः किमस्ति? दण्डेन घटः जायते, द्वितीयं पुण्येन ब्रह्मवर्चसं, तृतीयं पुण्येन दृष्टः हरिः इति उदाहरणत्रयम् अस्माभिः अत्र दृष्टम्। इदानीम् एतस्य अग्रिमः विषयः अस्ति, परन्तु इदानीम् अहं पश्यामि, एतत् करणं नाम क्रियामात्रविषयत्वं व्यापारनियतं च इति वाक्यस्य विवरणम् अहम् अग्रिमवर्गे करिष्यामि। तेन सह तस्य अनुबन्धविषयाः अपि सन्ति। तद् मम लक्ष्यं नासीत्, इदानीं समयः तु जातः अस्ति। इदानीम् एतस्य विवरणेन सह वयं श्वः आरम्भं कुर्मः। शान्तिमन्त्रेण अलङ्कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः।